सार्धसप्तवादनपर्यन्तं वा तत्पश्चात् पादोनसप्तवादनपर्यन्तं शक्यते, तदनन्तरं यदि केचन प्रश्नाः सन्ति तर्हि अथवा प्रश्नाः न स्युः चेत् अष्टवादनपर्यन्तं कर्तुं शक्यते। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। व्योम संस्कृत पाठशालायाः दशमानोत्सव सन्दर्भे आयोज्यमानायाः अस्याः विशिष्ट उपन्यासमालिकायाः चतुर्थे अस्मिन् उपन्यासे सर्वेषां स्वागतम्। अद्य अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र उपस्थितास्सन्ति सुप्रसिद्धाः विद्वद्वरेण्याः बहुभाषानिष्णाताः सत्कविशिरोमणयः शतावधानी इति उपाधेः मूर्धन्य उदाहरणत्वेन विराजमानाः शतावधानी रा गणेश महाभागाः सम्प्रति संस्कृत साहित्य कला अवधान प्रपंचेषु आबालवृद्धं वरीवृत्यते यशः प्रपंचः गणेश महाभागानां। तेषां परिचयः इति सर्वथा अनपेक्षितः एव, तथापि महतां चरित्रवर्णनम् अस्माकं प्रेरणादायकं भवति इति कानिचन वचनानि वच्मि। कर्णाटकेषु कोलारप्रदेशे जाताः गणेशमहाभागाः मेकानिकल् इञ्जिनियरिङ्ग् शास्त्रे बि इ पदवीं ततः मेटलर्जी विषये एम् एस् सि पदवीमपि प्राप्य तत्र संशोधनादिकार्यं व्यधासुः। कन्नडभाषायाम् अवधानकलाम् अधिकृत्य तैः विलिखितः प्रबन्धः डीलिट् इति उपाधिना पुरस्कृतः अस्ति। संस्कृतभाषायां तु तत्र काव्यं कोशाः साहित्यशास्त्रं धर्मशास्त्रम् इतिहासपुराणानि व्याकरणम् इत्येवं नैकेषु शास्त्रेषु महताश्रमेण महद्वैदुष्यम् आसादितमस्ति तत्र भवद्भिः आचार्यैः। तेषां प्रसिद्धिः तु अवधानेन इति सर्वविदितमस्ति। संस्कृतं तेलुगु कन्नडम् इत्येवं भाषात्रयेपि अवधाननिपुणाः, त्रयोदशशताधिकाः अष्टावधानकार्यक्रमाः तैः प्रपञ्चे भिन्नेषु क्षेत्रेषु निरूढाः सन्ति, बहवः शतावधानकार्यक्रमाः अपि निरूढाः। एवमेव तेषां लेखनकर्म अपि निरन्तरं प्रचलति। कन्नडभाषायां संस्कृतभाषायां बहवः ग्रन्थाः वैदुष्यपूर्णाः तैः विरचितास्सन्ति। कर्णाटकसर्वकारस्य राज्योत्सवप्रशस्तिः, साहित्य अकाडेमी अनुवादप्रशस्तिः इत्येवं बह्व्यः प्रशस्तयः वस्तुतः एतैः ताः प्रशस्तयः विभूषिताः इत्येव तथ्यम्। अद्य गणेशमहाभागाः अस्मान् उद्दिश्य काव्यमीमांसा इति विषयम् अधिकृत्य उद्बोधयन्ति। तेभ्यः साञ्जलिबन्धं नमस्कारान् विधाय व्योमसंस्थापक्षतः स्वागतं वच्मि। ॐ तत्सत्। जयति प्रतिभोल्लेखरूपिका शिल्पशालिनी चराचरचरित्रस्य चित्तभित्तिः सरस्वती, चराचरचरित्रस्य चित्रभित्तिः सरस्वती।
प्रणौमि क्वणदोङ्कार मणिघण्टा विभूषितां कविलोक कुटुम्बस्य सुप्तिधेनुं सरस्वतीं चिदानन्दकलां वाणीं वन्दे चन्द्रकलाधरां नैर्मल्यतारतम्येन बिम्बितां चित्तभित्तिषु नियतिकृतनियमरहिता ह्लादैकमयी अनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधती भारती कवेर्जयती रसषट्कैकविश्रान्ता कला धातुः किमुज्ज्वला अनन्तरसविस्तीर्णा सा कला खलु सत्कवेः सर्वेभ्यो सर्वाभ्यश्च नमस्काराः तदिदं प्रमोदस्थानं यत् योम्नः दशमानोत्सवः इति अग्रेण अचिरेणैव कालेन शतमानोत्सवमपि आसादयेत् इति आशासे भगवत्यां भारत्यां प्रार्थनाञ्च व्याहरोमि तथा च अत्यन्तं मधुरभाषिण्या तत्र भवत्या विद्वद्भगिन्या सौम्यया अहम् अत्यन्तं सौम्यविधिना परिचितः सत्या एता आशिषस्सन्तु इति अहम् आशासे अहं साञ्जलिबन्धुं प्रणमामि तथा च अन्ये सदस्याश्च ये वर्तन्ते अत्र श्रोतारः तेभ्यः सर्वेभ्यः सर्वाभ्यश्च नमो वाकं प्रशस्य साम्प्रतिकं विषयं काव्यमीमांसामधिकृत्य किञ्चित् प्रस्तोतुकामोऽस्मि अत्र तावत् काव्यमीमांसा नाम एकः ग्रन्थः एव वर्तते महाकवेः विद्वद्वतंसस्य राजशेखरस्य परन्तु तान्नाधिकृत्य वच्मि यतोहि एकदेशीया भवति प्रस्तुतिस्तदा तदर्थं सर्वदेशीयत्वेन काव्यमीमांसा नाम पोलिटिक्स् इति आङ्ग्लभाषया यद्व्यपदिशन्ति उपश्चितः तद्विषये वक्तुकामोऽस्मि काव्यं मन्तुकामाः काव्यस्य काव्यानां च मीमांसा काव्यमीमांसा मन्तुकां मन्तुः इच्छा यद्वर्तते सा इच्छैव काव्यमीमांसा इति शब्दशास्त्रविदाम् अपरोक्षं तन्नाम काव्यं कथम् आस्वाद्यं काव्यं कथम् आस्वादनीयं काव्यं नाम तत्र गीतं रूपकं चम्पूकाव्यं गद्यं पद्यम् इति सर्वमपि सन्निविष्टं भवति यतोहि काव्यमिति किं कवेः कर्म काव्यम् इति कथयन्ति परन्तु कविना भोजनं स्नानं सञ्चारः एवं नैकानि कर्माणि विधीयन्ते तदर्थम् अतिव्याप्तिदोषः स्यात् परन्तु कविः यदा प्रतिभाविष्टः व्युत्पत्त्या अभ्यासेन च समन्वितः यदा स्वकीयान् भावान् रमणीयया पद्धत्या व्याकरोति यदा सः अभिव्यक्तिं कुरुते अभिव्यञ्जयति तदा काव्यं भवति यदा कवेरनुभवः ध्वनिमार्गेण निस्सरति तदा काव्यं भवति इति तात्पर्यं सर्वाणि लक्षणानि सापवादानि सर्वाणि लक्षणानि किञ्चिदेव न्यूनातिरेकभावसंवलितानि इति प्रायेण आर्याः मन्यन्ते एवमेव अत्रापि विधेयं तथा च कवृ वर्णे इति धातुना वर्णनानिपुणः कविः इति ज्ञायते कविर्नाम कः वर्णनानिपुणः तदर्थमेव अत्यन्तं प्रसिद्धः आलङ्कारिकवरेण्यः महामहेश्वरः प्रायेण सहस्रं वर्षेभ्यः पूर्वं जगदिदम् अलङ्चकार अभिनवगुप्तपादः इति काश्मीराभिजनः तस्य अलङ्कारशास्त्रनाट्यशास्त्रादीनां विषये परमाचार्यः उपाध्यायः भट्टतौतः इति बभूव तस्य काव्यकौतुकम् इति दुर्दैवेन साम्प्रतिककाले अविद्यमानः ग्रन्थः वर्तते तत्र नादृशि कविरित्युक्तः ऋषिश्च किल दर्शनात् विचित्रभावधर्मांश तत्त्वप्रख्या च दर्शनम् इत्येवम् आरभ्य कतिपय श्लोकाः रचिताः दिष्ट्या एते श्लोकाः हेमचन्द्र इत्यनेन विदुषा स्वकीये काव्यानुशासनग्रन्थे रक्षितः निक्षिप्तश्च तत्र वर्णनानिपुणः कविः प्रज्ञानवनोन्मेषशालिनी प्रतिभामता तदनुप्राणनाजीवद्वर्णनानिपुणः कविः इत्येवं सुप्तिः दृश्यते तन्नाम वर्णनानिपुणः कविः वर्णना नाम का नैके जनाः साम्प्रतिके आधुनिके युगे
एवं मन्येरन् वर्णनाः अत्यं शिरोवेदनां जामितां वा उत्पादयन्ति यतो हि गड्डुलिका प्रवाहरूपेण विस्तृतरूपेण प्रपञ्चनं वा विग्लापनमेव वर्णना इति केषाञ्चन मतः मतं परन्तु तन्नथता कस्य वर्णना अनुभाव विभावानां वर्णना काव्यमुच्यते इदमपि तत्र भवतः भट्टतोतस्य वाक्यम् अनुभाव विभावानां वर्णना अनुभावो नाम कः विभावो नाम कः इति पश्चात् पश्यामः परन्तु एतदवधेयं तन्नाम भावाः अस्मासु सर्वेष्वपि विद्यन्ते सर्वत्र भावाः विद्यन्ते भवजीविनः वयं सर्वे अस्मत्सम्बन्धिनः चित्तवृत्तयः एव भावाः यदा एते भावाः चित्तवृत्तयः अत्यन्तं स्पृहणीयविधानेन वर्णीयन्ते कार्यकारणभावरूपेण वर्णीयन्ते तदा काव्यं भवति परन्तु नित्यव्यवहारे लोकव्यवहारे कार्यकारणभावः इति कथयन्ति परन्तु कलालोके कलाजगति अनुभावविभावात्मकम् इति कथयन्ति विभावो नाम कारणम् अनुभावो नाम कार्यम् इति तत्र अन्वयः महामहेश्वरः तत्र भवान् अभिनवगुप्तः नाट्यशास्त्रस्य व्याख्यायाम् अभिनवभारत्यां षष्ठाध्याये एवं मनुते यतोहि काव्यम् अथवा कला सर्वमपि लोकोत्तरम् लोकोत्तरं नाम अन्यूजुवल् इति न चिन्तितव्यं लोकोत्तरं नाम आस्वादार्थम् यतोहि साम्प्रतिके अथवा सर्वत्र सर्वस्मिन् काले सर्वेष्वपि देशेषु सर्वे भावाः न आस्वाद्याः भवन्ति न कोऽपि दुःख आस्वादम् इच्छति तथा न कोऽपि बीभत्सं स्वदितुं वाञ्छति तथैव न कोऽपि भयानक भयभावेन पीडितो भवितुम् इच्छति एवं केचन भावाः यथा भय क्रोध जुगुप्सादयः अवाञ्छिताः भवन्ति परन्तु काव्ये कलायाम् एतदपि इच्छन्ति एतानपि भावान् आस्वाद्यरूपं गतान् वञ्चन्ति जनाः अन्यथा कथं वा हारर् फिल्म्स् इत्यादीनां दर्शने जनानां रुचिः अन्यथा कथं वा बीभत्सरसस्य आस्वादः बीभत्सरसो नाम कथं भवति वायलेन्स् अग्लिनेस् इत्यादिकं कथयन्ति खलु तथा एवमेव यदा अस्माभिः एते भावाः अस्मान्न पीडयन्ति एते भावाः तदा तानपि द्रष्टुं तानपि स्मरितुं वाञ्छन्ति तात्पर्यं दृष्टान्तरूपेण यदि वक्तुमिच्छामि तर्हि पञ्जरस्थं पश्यन्तु सिंहं वा पुण्डरीकं तन्नाम शार्दूलं व्याघ्रं वा करक्षं वा दीपिनं वा कमपि हिंसरं सत्त्वं पश्यन्तु यतोहि अयं हिंसः प्राणी पञ्जरस्था इति हेतुना अस्माभिः बहिस्थित्वा कथं वर्तते अस्य सिंहस्य गतिः कथं दृश्यते अस्य जृम्भणं कथं वर्तन्ते शटाः कथं धनुष्ट्राः विकराळाः करालाः दृश्यन्ते इत्येवम् आस्वादः अत्यन्तं रोचकः भवति परन्तु यदा वयं तु पञ्जरान्तर्गताः तर्हि पलायनमेव शरण्यं तदपि न शक्यते इति प्रायेण भीत्या निश्चेष्टाः मूर्छिता इव भवेम मारिता इव भवेम प्रायेण एवं वर्तते तन्नाम यदा भावाः किञ्चिदिव तन्नाम यदा अत्यन्तम् अस्वरसाः अथवा विरसाः अपि भावाः यदा किञ्चिदिव दूरेण दृष्टाः भवन्ति तर्हि अत्यन्तम् आस्वादार्थाः भवन्ति इति तात्पर्यम् अयमेव अंशः पाश्चात्यजगति सैकिक् डिस्टेन्स् इति कथयन्ति तन्नाम मानसिकं दूरं कमपि आदृत्य यदि पश्यामश्चेत् सर्वमपि सुन्दरं भवति वेदान्तिनां मतम् एवमेव वर्तते येषां वेदान्तपरिज्ञानं नास्ति ते साहित्यशास्त्रं सम्यक्तया अवगन्तुं न पारयन्ति तथैव येषां साहित्यपरिज्ञानं नास्ति तेषां वेदान्तपरिज्ञानं सुकरतया स्पृहणीयतया न भवति बहुधा कष्टेन ते वेदान्तं जानीयुः
कष्टेन ते वेदांत परिज्ञानं प्राप्नुयुः परन्तु न सुलभेन मार्गेण यतो हि वेदांतस्य शास्त्रस्य अत्यन्तं सुन्दरं उपलक्षणं दृष्टान्तभूतं तावत् काव्यं तदर्थमेव नीलकण्ठदीक्षितः कथयति परमात्मानं कविम् इति वर्णयति कविम् कविं कृत्वा वर्णयन्ति वेदाः न तु तार्किकं न तु शाब्दिकम् इति नीलकण्ठदीक्षितस्य शिवलीलार्णवस्य उपक्रमे आदौ एव प्रथमे सर्गे एवं व्यपदिष्टं भवति तन्नाम अस्माभिर्ज्ञायते परमात्मा यथा क्रीडति लोकेन सह लोकं निर्माय तस्मिन् अन्तर्भूतः तत्सृष्ट्वा तदेव अनुप्राविशत् इत्याह तत्र भवति श्रुति एवं तया सह तन्नाम जगत्या सह खेलति इति एवमपि अपारे काव्यसंसारे कविरेव प्रजापतिः यथास्मै रोचते विश्वं तथेदं परिवर्त्यते अथवा तथेदम् अनुभूयते इति मदीयं पाठान्तरम् आनन्दवर्धनस्य वाक्यमिदम् इमं भवति इति तन्नाम भाव एव किञ्चिदिव दूरेण सेफ् डिस्टेन्स् इति वक्तुमलं तथा स्वदितुं शक्यते इति तदर्थमेव अत्र लोकस्य कार्यकारणभावः न लगति लोकोत्तरं नाम तदेव न तु लोकबाह्यमिति तन्नाम बहवः जनाः अस्मत्परम्पराम् अस्मत्परिभाषासरणिम् अजानन्तः वृथा मोघमक्षिपन्ति केवलं मौखर्यं भजन्ति तत्तु अत्यन्तम् असत् हेयमेव यतोहि लोकोत्तरं नाम लोके सन्नपि यथा इदानीं विमानं लोके विद्यमानमपि भुवः गुरुत्वाकर्षणशक्तिम् अतीत्य गच्छति खलु इट् फ्लोस् अगेन्स्ट् ग्राविटेशन् एवं भवति तत्र प्रतिभाकारणम् इति कलासु काव्येषु वेदान्तशास्त्रे तावत् अपरोक्षानुभवः कारणम् इति आस्ताम् वेदान्तसाहित्यशास्त्रयोः सामानाधिकरणं कथं वर्तते इति अन्यदेव अधिकरणं नास्माकं तत्र इदानीं प्रपञ्चनावकाशः केवलं साहित्यमीमांसामधिकृत्य पश्यामश्चेत् वर्णनानाम विभावानुभावानां संयोजनम् इति तदेव यत् तत्र भवता भरतेन मुनिना साहित्यशास्त्रस्य प्रवर्तकेन महर्षिणा यदुक्तं नाट्यशास्त्रे तत्र विभावानुभावव्यभिचारसंयोगाद् रसनिष्पत्तिः इति रससूत्रं तदेव बहुकालानन्तरं प्रायेण स्थूलरूपेण यथा तदुच्यते पारम्परिकन्यायेन दूरस्थदायादरूपेण टि एस् एलियट् इत्यनेन विदुषा कविना नाटककारेण च व्यतीते शताब्दे एवम् अब्जेक्टिव् कोरिलेटिव् इत्यपि कथितं कस्मात् मया पाश्चात्यतत्त्वानां तत्रत्र प्रपञ्चनं क्रियते इति चेत् अस्मदीयम् इदं काव्यमीमांसातत्त्वं न कालबाह्यं न तु देशबाह्यं तदिदं वस्तुतन्त्रं शङ्करभगवत्पादानां परिभाषाम् अनुसन्धाय यदि वच्मि तर्हि अस्मदीयं शास्त्रं वस्तुतन्त्रं प्रपञ्चयति रसं वा ध्वनिं वा वक्रोक्तिं वा औचित्यं वा तत्त्वं तत्त्वचतुष्टयम् इति अहं मन्ये एतत् तत्त्वचतुष्टयं तु काव्यमीमांसायाः वस्तुतन्त्रभूतं तदर्थमेव वस्तुतन्त्रं सर्वत्र निर्निबन्धरूपेण विद्यते तत्र न क्वापि हानिः भवति परन्तु रूपनिष्ठानि नैकानि भवन्ति खलु तानि सर्वाणि देशकालाधीनतया विद्यन्ते एवं वर्तते कथम् अनुभावविभावानां वर्णना एकम् उदाहरणं वच्मि इदानीं पश्यामः शाकुन्तलस्य एकं श्लोकं तत्र तृतीयाङ्के नायकः दुष्यन्तः कथयति शकुन्तलया यदा प्रणयपत्रं लिख्यमानमासीत् विरचयन्ति ता तदा दुष्यन्तेन दृष्टा प्रणयः अन्य परस्परं प्रणयः अपि विदितः तत्पश्चात् शकुन्तला सलज्जं गच्छति लज्जिता शकुन्तला गच्छति सन्तुष्टहृदय दुष्यन्तः तथैव लतामण्डपे एव तिष्ठति तदा दुष्यन्तः चिन्तयति एवं शकुन्तला कीदृशी आसीत् इति तेन तावत् प्रणयार्थं किञ्चिदिव औद्धत्यम् आचरितं दुष्यन्तेन
तदा सः एवं मनुते शकुन्तलया अत्यन्तम् अभिजात्येन दुष्यन्तः दूरीकृतः संयमम् आरूढसंयम किञ्चिदिव गम्भीरया गत्या दुष्यन्तं वारयामास तदुच्यते कविना दुष्यन्तमुखेन अत्यन्तं सुन्दरं पद्यं मुहुरङ्गुलिसंवृताधरोष्ठं प्रतिषेधाक्षरविक्लवाभिरामं मुखमंस विवर्ति पक्ष्मलाक्ष्याः कथमप्युन्नमितं न चुम्बितन्तु प्रत्यक्षरलक्ष पारितोषकार्थम् इदं पद्यं मुहुरङ्गुलिसंवृताधरोष्ठं शकुन्तलया बुहुः मुहुः ओष्ठाधरौ आच्छादिताः आच्छादितौ अङ्गुलीभिः एवं मुहुरङ्गुलिसंवृताधरोष्ठम् इदानीं चलनचित्रेष्वपि नायिकाः एवं कुर्वन्ति मुहुरङ्गुलिसंवृताधरोष्ठं परन्तु न सम्पूर्णतया आच्छादितम् ओष्ठादरौ तु न सम्पूर्णतया आच्छादितौ प्रतिषेधाक्षरविक्लवाभिरामं मा पौरव रक्ष विनयं मा उद्धतो भव इत्येवं कथनसमये कथं तस्याः ओष्ठाधरविन्यासः आसीत् मुखविन्यासः आसीत् अयञ्च विन्यासः अत्यन्तं सुन्दरः आसीत् प्रतिषेधाक्षरविक्लवाभिरामं प्रतिषेधाक्षरोच्चारणकाल एव मुखस्य भङ्गी अत्यन्तं सुन्दरी सस्पृहा आसीत् प्रतिषेधाक्षरविक्लवाभिरामं मुखमंसविवर्ति तस्य सा परामुखी समजने मुखमंसविवर्ति अंशदेशम् आश्रयति स्म अंशदेशम् अनुगच्छति स्म मुखम् एवं मुखमंसविवर्ति पक्ष्मलाक्ष्याः पक्ष्मलाक्षी नाम अत्यन्तं सुन्दराणि पक्ष्माणि यस्याः सा पक्ष्मलाक्षी अत्यन्तं सुन्दरतया प्रस्फुटे नेत्रे भवतः स्मः एवं मुखमंसविवर्ति पक्ष्मलाक्ष्याः एवं मुखम् एवं परावृत्य एवं परावृत्तमुखं प्रत्येक आवृत्य न उन्नमितं न चुम्बितं तेन कथञ्चिदपि मुखम् उन्नेतुं तथा चुम्बितुमपि अशक्यमासीत् इति अत्र तावत् शृङ्गारः विद्यते चुम्बनाकाङ्क्षी अभूत् दुष्यन्तः इति न किञ्चिदपि उक्तम् अत्यन्तं सभ्यरूपेण सुन्दररूपेण सर्वमिदं सर्वश्च देहव्यापारः वर्णितः एवं बॉडी रियाक्षन् इति कथयन्ति खलु दैहिकी प्रतिक्रिया इति तां प्रतिक्रियाम् अनुभावं कथयन्ति विभावो नाम कः अन्तरङ्गे विद्यमानः प्रणयः रतिः स्थायिभावः रतिः शृङ्गारस्य स्थायिभावः रतिः द पर्मनेंट डॉर्मेंट इमोशन इति कथयितुम् अलम् शृङ्गारस्य अभिव्यक्तिः तया एवं कृतं शारीरिकी अभिव्यक्तिः ईदृशी जाता तन्नाम कॉज कारणं प्रतिभावः कार्यम् अनुभावः मुहुरङ्गुलिसंवृताधरोष्ठं प्रतिषेधाक्षरविक्लवाभिरामं अंशविवर्तिमुखं पक्ष्मलाक्षित्वं कथमपि उन्नमितं न चुम्बितं तु तत्र दुष्यन्तस्यापि कार्यं मेटबॉलिज्म शारीरिक्यः विक्रियाः इति वक्तुं शक्यन्ते एवम् अत्र वर्णनेनैव एवं वर्णनेन किञ्चिदिव सौन्दर्यं जातं सौन्दर्यम् उत्पन्नं सौन्दर्यं प्रतीतं नो चेत् शकुन्तला दुष्यन्तं वारयामास दुष्यन्तः शकुन्तलां चुम्बितुं प्रचक्रमे इत्येवं कथनेन पेपर् स्टेट्मेंट अपि न भवितुम् अर्हति साम्प्रतिके युगे पत्रिकावार्ताः अपि अत्यन्तं रोचक्याः भवन्ति तस्मात् वार्ता नाम ड्रै इन्फर्मेशन् ड्रै न्यूस् इति एतां सर्वां वार्तां प्रचक्षन्ते इति भामहः पूर्वमेव आह काव्येऽलङ्कारसंहिते स्वकीये शास्त्रग्रन्थे तदर्थम् एवं स्यात् एवं कथनेन विना यदुच्यते तत्र सौन्दर्यम् अन्यदपि उदाहरणं स्वीकरोमि पद्यावली इति रूपगोस्वामिना तत्र भवता महता प्रयत्नेन नैकानि सुन्दराणि पद्यानि सङ्कलितानि कृष्णभक्तिपराणि गौडीयवैष्णवपरम्परायाः आचार्य खलु रूपगोस्वामी तेन सङ्कलितानि सन्दृब्धानि एतानि पद्यानि तत्र मागायित्यपमङ्गलं व्रज किल स्नेहेन शून्यं वचः
तिष्ठेति प्रभुता यथा रुचि कुरुष्व अत्राप्युदासीनता नो जीवामि विना त्वयेति वचनं संभाव्यते वानव तन्मां शिक्षय कृष्ण यत् समुचितं वाक्यं त्वयि प्रस्थिते इति वदति राधा। यदा कृष्णः जिगमिषुः मधुरां प्रति तदा गोकुलस्थ अथवा वृंदावनस्थ गृहिणी राधा इवं कृष्णं प्रार्थयते मागा मा गच्छत्वं इति कथनेन अमंगलम् अस्मत् संप्रदाये एवं वर्तते कोऽपि बंधुः आगत्य जिगमिषुः प्रस्थातुकामः तर्हि मा गच्छ इति न वक्तव्यम् न शुभशकुनं तत् इति मागा इत्यपमंगलम् व्रज किल गच्छ इत्येत् स्नेहेन शून्यं वचः अत्यन्तं स्नेहरहितं एतत् शुष्कं निर्घृणं भवति तिष्ठ अत्रैव त्वं तिष्ठ इत्येत् अधुनातनाः अधुनातन्यः नायिकाः एवं वदेरन् वदेयुः परन्तु तत्कालीन राधा न वक्तुं पारयति अत्यन्तम् उत्तमनायिका खलु तिष्ठेति प्रभुता धार्ष्ट्यं न प्रदर्शयति यथा रुचि कुरुष्व अत्यन्तं न्यूट्रल् रूपेण वक्तुं शक्यते वेरि कन्वीनियण्ट् यथा रुचि कुरुष्व स्वातन्त्र्यमपि दत्तं स्नेहोऽपि न दत्तः किं तेन कर्म किं तेन प्रयोजनं तिष्ठेति प्रभुता यथा रुचि कुरुष्व अत्रापि उदासीनता नो जीवामि वेरि ड्रमाटिक् मेलोड्रमाटिक् वेरि रोमांटिक् नो जीवामि विना त्वयेति वचनं संभाव्यते वा न वा हे कृष्णा त्वया विरहिता अहं म्रिये इति न शक्यते इति न भवति तर्हि अत्यन्तं निन्दनीयं शोच्यं खलु संवृत्तं तदर्थं यथा रुचि कुरुष्व नो जीवामि विना त्वयेति वचनं संभाव्यते वा न वा राधायामेव एवं संशीतिः तर्हि मादृशाम् अस्मादृशां सामान्यानां कावागतिः तस्मात् प्रणयेपि अलीकं न वक्तव्यम् तस्मात् कृष्ण यदा त्वं प्रस्थितोऽसि तन्मां शिक्षय कृष्ण यत् समुचितं वाक्यं त्वयि प्रस्थिते प्रस्थिते त्वयि तत्र तत्सप्तम्याः अत्यन्तं स्पृहणीयः प्रयोगः कृतः यदा इदमिदानीं प्रस्थापितामोऽसि तदा किञ्चिदिव मां पाठय मां शिक्षय किं वक्तव्यं किं न वक्तव्यमिति आल् दि पासिबिलिटीस् आर् एक्सास्टेड् सर्वे च प्रियायाः पुरस्ताः इदानीं विद्यमानं न किञ्चिदपि विद्यते वाचः त्वं शुश्रः खलु तस्मात् शिक्षय माम् इति प्रार्थयते सा राधा। तत्र कथनेन विनैव वाच्यवृत्त्या विनैव हे कृष्ण त्वं न क्वापि गन्तुं समर्थः अत्रैव तिष्ठ त्वया विना नाहं जीवामि इति सर्वोऽपि भावः अत्रैव निहितः सूचनारूपेण इमुम् अमुमेव अंशं ध्वनिं कथयन्ति अलङ्कारिकाः। तन्नाम कथनेन विना द अन्सेड् इस् दि मोस्ट् ब्यूटिफुल् तदुच्यते खलु पाश्चात्य कविवर्यः कीट्स् एवं ओड् आन् ए ग्रीसियन् नर्न् इति काव्यं स्वकीये काव्यप्रबन्धे तत्र कथयति हर्ड् मेलडीस् आर् स्वीट् बट् दोस् आर् अन्हर्ड् आर् स्वीटर् इति एवं विद्यते। तन्नाम अहं त्वां परमातिपरमरूपेण कामयामि त्वया विना न जीवितुमपि शक्नोमि इति शुष्कवाक्येन राधाकृष्णयोर्मध्ये यादृगासीत् प्रेम इति न ज्ञातुं शक्यते। केवलम् इन्फर्मेशन् रूपेण वार्तारूपेण भवति परन्तु अनुभवरूपेण न भवति। अनेन पर्यायक्रमेण पर्यायक्रममेव वक्रताव्यापारः इति कथयन्ति व्यापारम् इति कथयन्ति कुन्तकः अस्य प्रस्थानस्य परमाचार्यः आस्ताम्। कस्मात् इदम् उदाहरणम् एवम् उपस्थापितम् इति चेत् एवं काव्ये तावत् वाच्यवृत्तिमाश्रित्य न किञ्चिदपि वक्तव्यम् अनुभावविभावानां वर्णनाकार्या सा च वर्णना पर्यायरूपेण भवेत् न केवलं मध्यकालीनानाम् अथवा अर्वाचीनकालिकानां कवीनां स्थितिः ईदृशी पूर्वतनानां प्राक्तनानां चिरन्तनानाम् आदिकवेरपि एवमेव मार्गः। रामायणादेकं श्लोकम् अहम् उपस्थापयामि न च सङ्कुचिता पन्थाः येन वाली गतो हतः समये तिष्ठ सुग्रीव मा वालि पथमन्वगाः। किष्किन्धाकाण्डे वर्तते रामस्य वाक्यम्।
यदा सुग्रीवः रामे प्राप्त स्नेहः अग्निसाक्षिकं कृत स्नेहः तत्पश्चात् तन्नाम वायुवधानन्तरं प्राप्त राज्यः संपूर्णतया विसस्मार कार्यमेव अत्यन्तं भोगनिमग्नः अभूत् तदा लक्ष्मणद्वारा रामः स्वकीयं सन्देशं प्रेषयामास एवं सन्देशे वर्तते न च संकुचितात्मन्ता येन वाली गतोहतः हे सुग्रीव येन मार्गेण येन पथा गतः वाली कुत्र गतः अन्तकस्य पुरङ्गतः येन वाली गतः पथः समये तिष्ठ समयो नाम त्वं काले साह्यं कुरु कालबाह्यं साह्यम् अत्यन्तं निष्प्रयोजकमेव काले साह्यं कुरु तथा समयो नाम पैक्ट् अग्रिमेण्ट् इत्यपि भवति तन्नाम राम सुग्रीवयोर्मध्ये काचित् व्यवस्था आसीत् इदानीं वालिवधानन्तरं त्वयि निक्षिप् राज्यं त्वयि निक्षिप्तं भवति पत्नी च प्राप्नोति परन्तु मामपि एवं प्रतार्थीकुरु साह्येन यथा यतो येन सीताम् अहं प्राप्नुयाम् इति रामः एवं व्यवस्थां कारयामास हनुमन्तसाक्षिकम् अग्निसाक्षिकं च अत्र समये तिष्ठ सुग्रीव मावाली पथमन्वगाः वालिनः मार्गः इदानीमपि सुविस्तृतः वर्तते विस्तारो मार्गः विद्यते एव न च सङ्कुचितो जातः द पाथ् बै विच् वाली वेण्ट् अण्ड् डैड् आर् किल्ड् दट् पाथ् इस् नाट् इट् नेरोड् नाट् इट् क्लोस्ड् तन्नाम त्वमपि म्रियसे त्वमपि वधो भविष्यसि इति तात्पर्यं तन्नाम अकथनेनैव कथितम् एवं मुक्तिवैचित्र्यम् अलङ्कारः इति कथयन्ति अत्र पर्यायोक्तः इति कश्चन अलङ्कारो विद्यते एक्स्प्रेसिङ्ग् इन् ए कन्वीनियर् मेनर् इन् ए डिफरेण्ट् मेनर् तदुच्यते खलु आधुनिके काले आल्टर्नेटिङ्ग् थिङ्किङ्ग् औट् आफ् बाक्स् थिङ्किङ्ग् इति पेरलल् थिङ्किङ्ग् सर्वमपि एवमेव यत् सर्वं ज्ञातुकामैः अवश्यम् अलङ्कारशास्त्रं भजनीयं सेव्यं येन शताधिकाः वर्तन्ते अलङ्काराः तत्र प्रत्येकमपि एवमेव नूतनविच्छित्ति जातं भवति तन्नाम मुक्तिवैचित्र्यम् एव वर्णनाय न केवलं शुष्कः शुष्कं निरूपणं यदुच्यते खलु शुष्को वृक्षः तिष्ठत्यग्रे तदुपरि कश्चित् सर्पोऽप्यस्ति एवं न अत्यन्तं सुन्दरेण विधानेन वक्तव्यम् इति भवति तथा पश्यन्तु नाम सामान्यतः उच्यते चेत् न क्वापि आसक्तिर्भवति इदानीं पश्यन्तु अड्वर्टैस्मेण्ट् इति भवन्ति खलु जयोपाख्यानानि तत्र कथं वैचित्र्यं वर्तते कस्यापि पाकसामग्रेः संभारपदार्थस्य अड्वर्टैस्मेण्ट् इति चेत् क्वापि गृहे क्वचिदपि कोणे मूले नगरस्य कस्मिन्नपि कोणे गृहिणी पाकं कुरुते यदा पचति सा तदा पाकस्य गन्धः यथा सम्पुष्पतस्य वृक्षस्य दूराद् गन्धो वाति इत्येवं सुदूरं गच्छति परिमलवातः मार्गे वाहनसम्मर्दे निविष्टः तत्पतिः तस्य गन्धम् आघ्राय तत्क्षणमेव अनुपदमेव सः स्वैरविहारी गरुडैव गगनमार्गेण बुद्धिः समागत्य भोजनशालां प्रविशति इस् आन् दि डैनिङ्ग् टेबल् भोजनोत्पीठिकायां सज्ज एव तन्नाम अतिशयोक्तिः खलु तत्र अस्माभिः एवं कर्तुं शक्यते वा इदानीन्तने बेङ्गलूरुनगरे न मनसापि न स्वप्नेपि परब्रह्मापि एवम् आचरितुं न प्रभवति अस्ताम् एवम् उत्प्रेक्षा अतिशयोक्तादयः सर्वत्र अलङ्कारे जीवातुभूताः एवम् अतिशयरूपेण करणम् एव वर्णनं परन्तु एतैः सर्वैरपि न वक्तुं शक्यते तदा न वक्तुं शक्यते इत्येव अत्यन्तं सुन्दरेण विधानेन वक्तव्यम् My inability to express itself has to be efficiently expressed. Tannama ashaktimeva shaktim purvanaha kavayo virajante. Tatra bhavadam appaya dikshitendranam ekam shlokam uttankayami. Tatra varadarajastave vidyate
यस्मिन् जहात्यतिशयोक्तिरलङ्कृतित्वं न्यूनोपमात्रमुपमा सकला तथैव सूक्ष्मस्वभावकलनापि न हि प्रतर्क्य तद्वर्णयामि भवतः कथमाभिरूप्यम् वरराजस्वामिनं स्तौति अपि दीक्षितेन्द्रः यस्मिन् जहात्यतिशयोक्तिरलङ्कृतित्वम् अतिशयो नाम एक्साजरेशन् हैपरबोल् इति कथयितुं शक्यते अतिरञ्जितरूपेण असम्भाव्यम् असम्भाव्यम् असिद्धमपि सिद्धमेव वक्तुम् इदं न मुखं भूतलगतं चन्द्रबिम्बम् इति उच्यते चेत् अतिशयोक्तिः स्थूलरूपेण अतिशयोक्तिर्नाम अध्यवसायः इति कथयन्ति अलङ्कारिकाः परमात्मनि कथं वा अतिशयोक्तिं कर्तुं सः महतः महान् महीयान् भूमा भूमयैव तत्स्वरूपं भूमैव तत्स्वरूपं तस्मात् अतिशयोक्तिः न लगति उपमां कुर्मः चेत् प्रायेण सर्वत्र सादृश्यार्थम् उत्तमानि एव वस्तूनि स्वीकार्याणि मुखं चन्द्रबिम्बमिव इति वक्तव्यं न तु मुखं स्टेन्लेस् स्टील् प्लेट् इव इति न वक्तव्यम् अथवा नेत्रं कमलमिव न तु नेत्रं तावत् गोलिका इव गुलिका इव न वक्तव्यम् एवं सुन्दररूपेण वक्तव्यं रामः शिवधनुर्बभञ्ज कथं बभञ्ज इति चेत् यथा बालः वृक्षस्य तामपि शाखां भुङ्क्ते तथा बभञ्ज इति न वक्तव्यम् परन्तु अतिशयरूपेण वक्तव्यं तदर्थम् उपमायां हीनोपमः निन्दास्पदम् एव तस्मात् परमात्मनः काम् उपमां दातुम् अस्माभिः शक्यते सर्वोपमा च हीनोपमत्वेन भवति न्यूनोपमात्मम् उपमा सकला तथैव तर्हि स्वभावोक्तिमेव कुर्मः परमात्मा परमात्मैव वर्तते चेत् सूक्ष्मस्वभावो नाम स्वभावोक्ति वेरि डीटेल्ड् अप्रोच् परन्तु अणोरणीयान् सः न केवलं महतो महीयान् अणोरणीयांश्च तस्मात् तद्वर्णयामि भवतः कथमाभिरूप्यं भवतः रूपं कथञ्चिदपि वर्णयितुं नाहं शक्नोमि तदर्थं निरुपाय अस्मि इति इनबिलिटी अशक्तिरेव अत्यन्तं सुन्दरतया उक्तम् मन्ये निजस्खलन दोषमवर्जनीयम् अन्यस्य मूर्धि विनिवेश बहिर्बभूषुः देवी गिरामपि आविश्य देव वदनानि महाकवीनां देवी गिरामपि तवस्तव मातनोति इति अस्मिन्नेव वरदराजस्तवे आरम्भ एव दीक्षितेन्द्राः कथयन्ति वाणी च साक्षात् सरस्वत्यपि स्तोतुकामा परमात्मानं स्तोतुम् इच्छया सः परन्तु निजस्खलनदोषम् अवर्जनीयम् परमात्मानं स्तोतुम् अत्यन्तं कष्टमिति ज्ञात्वैव सः तद्दोषम् अन्यस्य मूर्धि विनिवेश्य बहिर्बभूषुः अन्येषां शिरसि पातयित्वा बहिर्गन्तुम् अत्यन्तं जागरूका सः अत्यन्तं धीमती वाग्देवता महाकवीनां वदनेषु आविश्य एवं स्तोत्राणि कारयति करोति च इति तन्नाम परमात्मनः स्तुतिः कथम् अत्यन्तं दुःशका इति कविना विदुषा महाज्ञानिना तत्त्वविद अप्पय्य दीक्षितेन्द्रेण एवं कथितं तन्नाम वर्णनं नाम ईदृशं भवेत् तादृशी एव वर्णना इति मन्यन्ते महाविद्वांसः अलङ्कारिकाः तदर्थं काव्यं नाम किं कवेः कर्म इति चेत् वर्णनानिपुणकविः कवेः वर्णनं तत्र कथापि तत्रैव वर्तते कथायां स्वारस्यं स्यात् तन्नाम कथापि वर्णिता भवति वर्ण इति शब्दस्य विस्तरणम् इत्यपि वर्तते अर्थात् यथा रागालापः क्रियते पूर्वस्मिन् काले गीतशास्त्रादिषु ग्रन्थेषु एवं वर्ण उपक्रमः इति चेत् रागविस्तरणम् इत्यासीत् इदानीमपि वर्ण इति कश्चन गेयप्रबन्धो विद्यते कर्णाटकसङ्गीतपद्धतौ तत्रापि एवं रागविस्तरणमेव अत्यन्तं सोपज्ञया रीत्या क्रियते अस्माकम् एवं कस्मात् अहं विषयान्तरं करोमि चेत् कथं साहित्यशास्त्रमिदं सर्वपार्षदम् इति सर्वेषामपि शास्त्राणां सर्वासामपि कलानां संवादीभूतम् इति निरूपयितुं
सन्दर्भत्वेन वच्मि साहित्यमीमांसा अथवा काव्यमीमांसा अलङ्कारशास्त्रम् इति सर्व विभिन्न नामभिः उक्तमिदं शास्त्रं तु सर्वासु कलास्वपि लगति सर्वकलानां मीमांसार्थम् एषा पद्धतिः आश्रयणीया भवति। अस्तु, पुनः पश्यामः तत्र काव्यमीमांसायाम् उक्तं काव्यसौन्दर्यस्य आस्वादः भवति कथम्। अहं वच्मि, मयैव उक्तं चतुस्तम्भात्मकं शास्त्रमिदम् इति, रसः ध्वनिः औचित्यम् उपक्रता इति। तत्र वक्रता नाम रमणीयविधानेन निर्माणं वाग्व्यापारः, रमणीयवाग्व्यापारः, विदग्धभङ्गी भणितिः इति वदन्ति। एवं बहु सङ्कीर्णशब्दजालेन सर्वे भ्रान्ताः मा भवन्तु, तथा सर्वे भीताः अपि मा भवन्तु। केवलं महाकवीनां विदुषां वाक्यानां उट्टङ्कनेन मदीयं बल्बजं वाक्यं पुष्टं स्यादिति अभीप्सा मम। तत्र पश्यामश्चेत् वक्रोक्तिः नाम ऑब्लिक एक्सप्रेशन् इति कथयन्ति, पर्यायक्रमेण कथनीयं, रमणीयविधानेन कथनीयम् इति, अट्राक्टिव् एक्सप्रेशन् इति वक्तुं शक्यते। सङ्गीते गानेपि वर्तते, नृत्येपि वर्तते, चित्रेपि वर्तते, शिल्पेपि वर्तते, सर्वत्र एवमेव नवीनतया। वेदेष्वपि एवं विद्यते, अप्पय्य दीक्षितेन्द्रः तदर्थमेव सप्तमवेदाङ्गत्वेन साहित्यशास्त्रं स्वीकार्यम् इति कथयन्ति। राजशेखरः साहित्यं पञ्चमी विद्या इति कथयति, चतस्रा विद्याः, त्रयी अन्वीक्षिकी, वार्ता, दण्डनीतिः इति चतस्रा विद्याः इति आह। तत्र भवान् कौटिल्यः अर्थशास्त्रे, राजशेखरः पञ्चमी साहित्यविद्या इति। एवं सर्वत्र साहित्यविद्यायाः आवश्यकता वर्तते। तत्र पब्लिक् एक्स्प्रेशन् इति मया उक्तं खलु, तत् पश्यामः। मानवन्तः अभिमानिनः मानशौर्यजीविनः न अपमानं सहन्ते, पीपल् आफ् सेल्फ् रेस्पेक्ट् विल् नेवर् टालरेट् इन्सल्ट्। एतत् सर्वे जनाः जानन्ति। भर्तृहरिः भगवान् हरिः तत्र एवं अचष्टे स्वकीये नीतिशतके क्षुक्षामोऽपि जराकृशोऽपि शिथिलप्रायोऽपि कष्टां दशामापन्नोऽपि विपन्नदीधितिरपि प्राणेषु मुञ्चत्स्वपि मत्तेभिन्द्रविभिन्नकुम्भपिशितग्रासैकबद्धस्पृह किं जीर्णं तृणमत्ति मानमहताम् अग्रेसरकेसरी। सिंहः कृशस्सन्नपि वृद्धस्सन्नपि दुर्बलस्सन्नपि पराधीनस्सन्नपि किं जीर्णं तृणं खादति, किं जीर्णं तृणमस्ति न। कन्नडभाषायाम् एकः अभाणको विद्यते, हुलि हसदरु हुल्लुमेयोल्ल, बुभुक्षुस्सन्नपि व्याघ्रो न तृणां चरति न घासं चरति खलु। एवमेव तथा तात्पर्यमिदं। परन्तु कथं वर्णितं, सिंहः कथमासीत् पूर्वं, मत्तेभेन्द्रविभिन्नकुम्भपिशितग्रासैकबद्धस्पृह, चत्वारः पादाः अत्र वर्तन्ते शार्दूले क्रीडिते छन्दसि। पूर्वं यौवने मृगराजः, साक्षात् मृगराजः आसीत् सिंहः। कीदृशः, मत्तेभेन्द्रविभिन्नकुम्भपिशितग्रासैकबद्धस्पृहः, मत्तेभस्य मदोन्मत्तस्य कस्यचन मातङ्गस्य कुम्भस्थले विद्यमानस्य मांसराशेः आस्वादने एव तृप्तान्तरङ्गः यस्य, तादृशः आसीत् सिंहः। मत्तेभेन्द्र विभिन्न कुम्भ पिशित मांसम आस्वादने पिशित ग्रासैक, ग्रासो नाम कवलम, तुत्तु इति कथयन्ति खलु, मार्सेल फुड। मत्तेभेन्द्र विभिन्न कुम्भ पिशित ग्रासैक बद्धस्पृह किं जीर्णं तृणमत्ति, किम् अत्यन्तं शुष्कं बल्बजं घासं तृणवाति चरति नैव, बुभुक्षिता इव म्रियते परन्तु न तृणां चरति, एवं तृणं चरति। कस्मात् ईदृशी स्थितिः इदानीं वर्तते कथं, क्षुत्क्षामः शिथिलप्रायः कष्टां दशम् आपन्नः विपन्नदीतिः दीदितिः प्राणेषु मुञ्चत्सु अपि, तत्र सप्तमी, इस् अबौट् टु लिव् इस् बाडि अबौट् टु डै। अत्र पूर्वार्थे एवम् अत्यन्तं व्यस्तानि
पदानि प्रयुक्तानि विप्रकीर्णाः शब्दाः चुत्क्षावो जराकृशोपि शिथिलप्रायोपि कष्टां दशाम् आपन्नोपि विपन्नदीधितिरपि दीधितिः नाम कान्तिः वर्चः नास्ति प्राणेषु मुञ्चत्सु अपि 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 इति षड्वारम् एवं सन्नपि सिंहो न तृणं चरति अत्र रचनां पश्यन्तु वक्रोक्तिः इयमेव अत्र साम्प्रतिकी स्थितिः सिंहस्य अत्यन्तं दुर्बला क्षुब्धा अत्यन्तं बल्बजा पेशला अत्यन्तं स्खलिता स्थितिः वर्तते पूर्वं नासीत् तस्मात् कान्ट्रास्ट् इति कथयन्ति खलु वैसदृश्यं च पालितम् मतेभेन्द्र विभिन्न कुम्भ पिशित ग्रासैक बद्धस्थ एकैव समासः आन्तम् एकैव समग्रं पादमपि समासः एषः अत्यन्तं विस्तृतरूपेण व्याप्नोति किं जीर्णं तृणमस्ति प्रश्नः अस्मानेव पृच्छति कवि उत्तरम् अस्माभिरेव दातव्यम् इति किं जीर्णं तृणमस्ति नैव किं जीर्णं तृणमस्ति कस्मात् मानमहतामग्रे सर्केसरि एकारं पश्यन्तु एकारस्य उत्तालस्वरूपं भवति ध्वनेः उत्तालत्वेन विना एकारस्य उच्चारणमेव कष्टकरम् ए इति वक्तुं न शक्यते ए इति वक्तव्यं तस्मादेव दूरे यदि कोऽपि विद्यते असौ वर्तते रामः हे राम ए इति कथयामः तत् हे राम एकारस्य एवम् ई रामः आ रामः ऊ रामः इति न भवति ए देशीयभाषास्वपि हे अम् हियर् आङ्ग्लभाषया ए बारो इल्नि ए वाडा इङ्गे ए इकड रार एवं भवति सर्वास्वपि भाषासु ए भाय् इदरावो पश्यन्तु नाम तन्नाम एकारस्य कथम् उत्कर्षः केसरी मानमातामग्रेसर केसरी एवं कृते वा दीपशिखा यदि समुन्नता दीप्यमाना भ्राजते यदा दीपशिखा वयं न्यक्कुर्मः तथापि दीपशिखा ऊर्ध्वमेव गच्छति ऊर्ध्वागतिस्तस्य न कदाचित् न कदापि अधोगतिः एवमेव मानः तां वर्तते एवं रचना क्रियते चेत् वक्रोक्तिः एवं रामाय रामभद्राय रामचन्द्राय वेदसे मङ्गलं कोसलेन्द्राय महनीयगुणात्मने वा हे चन्द्रचूड मदनन्तकिशोलपाणि इति नामावलीनां सङ्ग्रथनेन काव्यं न भवति पद्यं भिन्नं काव्यं भिन्नं गद्यमपि काव्यं परन्तु गद्यं लिख्यते खलु वार्तापत्रिकासु तन्न काव्यं कविकल्पना विभावानुभावसामग्री विद्यते चेत् एवम् अलङ्कारशास्त्रं तन्नाम काव्यमीमांसाशास्त्रं कथयति अत्र वक्रोक्तिः नाम यूजुवल् एक्स्प्रेशन् आप्लिक् एक्स्प्रेशन् पर्यायरूपेण कथनम् अत्रैव गुणाः रीतयः अलङ्काराः इति सर्वे अंशाः अन्तर्गताः भवन्ति गुणो नाम वर्णानां गुणः वर्णानां गुणेन अर्थानां गुणानां सूचनं भवति अत्र पश्यन्तु क्षुत्क्षामोऽपि कर्कशाक्षराणि क्षुत्क्षामोऽपि क्षकाराणां क्षुत्क्षामोऽपि जरा कृशोऽपि कृशः इत्यत्र ऊष्मवर्णः शकार कृशोऽपि शिथिलां क्षुत्क्षामोऽपि जरा कृशोऽपि शिथिलोऽपि नष्टदीधितिरपि महाप्राणाः प्राणेषु मुञ्चत्स्वपि तन्नाम काठोर्यं तत्र वर्तते कठिनता अत्यन्तं दुस्थितिया साधिता सिंहेन काले कालस्य प्रभावः सर्वभक्षकः खलु कालः सर्वनियामकः कालः इति पूर्वं कथमासीत् मत्तेभेन्द्रविभिन्नकुम्भपिशितग्रासैकबद्धस्पृश पश्यन्तु अत्र ओष्ठवर्णानां व्यापारः मत्तेभेन्द्रविभिन्नकुम्भपिशितग्रासैकबद्धस्पृहः तन्नाम सप्त वा अष्टौ वा वर्तन्ते वर्णाः ओष्ठवर्णाः यदा ओष्ठसंयोजनं वियोजनं भवति यदा वयं भुज्महे भोजनास्वादकाले एवं भवति यदा वयं खादामः तदा ओष्ठव्यापारः एवं स्फुरति तन्नाम यदा पूर्वं सिंहः
मत्तेभस्य मदोन्मत्तस्य द्वितेन्द्रस्य कुम्भस्तरगतं मांसं स्वदति स्म तदा एवं भवति स्म तस्य मुखविन्यासः तस्य सूचनं वर्तते तन्नाम व्यञ्जकं भवेत् सर्वमपि व्यञ्जकं नाम सजेष्टि तथा इदानीं सर्वमपि शिथिलं तन्नाम व्यस्तपदैः वर्णनं पूर्वार्थे तृतीय पादे अखंड पदेन द लायन वाज इंटैक्ट फर्म हेल एंड हेल्दी फिट द फिटनेस इति कथयन्ति खलु सैव सा शक्तिरेव अखंड समास रूपेण तत्र ज्योतितं वर्तते परंतु तत्र वैसदृश्यमपि वर्तते कॉन्ट्रास्ट वर्तते तेन अवयं विषमालंकारः वदामः गुणाः वर्तन्ते शब्दगुणाः वर्तन्ते अत्र शब्दानां व्यञ्जकत्वं वर्तते वर्णानामपि व्यञ्जकत्वं वर्तते केसरी अग्रेसरः इति एकारे कथं वर्तते वैचित्र्यं तदपि मया उक्तम् एवं वर्णगताः गुणाः अर्थं पोषयन्ति तदनन्तरं शब्दगताः गुणाः अर्थगताः गुणाः अर्थालङ्कारं पोषयन्ति तत्पश्चापः कॉन्ट्रास्ट् भवति कंपेयर एंड कॉन्ट्रास्ट यथा वाल्मीकि रामायणे समायाति शूर्पणखा रामं चकमेसा तदा सुमुखं दुमुखी रामं वृत्तमध्यं महोदरी विशालक्षं विरूपाक्षी सुकेशं अम्रमूर्धजा तरुणं दारुणा वृद्धा दक्षिणं वामभाषिणी इत्याह तत्र भवान् आदिकविः रामः सुमुखः एषा दुर्मुखी रामः वृत्तमध्या एषा महोदरी अयं तु दक्षिणः एषा वामभाषिणी लेफ्टिस्ट दारुणा वृद्धा अयं तु तरुणः अयं पद्मपुत्राक्षः एषा तु मदोन्मत्त स्खलित गूर्णित नेत्रा एवं सर्वं भवति अनेनैव कथं मिस्मैच इति ज्ञायते खलु विषमालङ्कारः एवं विषमालङ्कारः अत्रापि योजितः तत्र भवता हरिणा महाकविना भर्तृहरिणा एवं रचनाविशेषः एव वक्रोक्तिः वक्रता इति इदानीं तत्र प्रत्यंशमपि प्रतिपदं प्रतिवर्णमपि सूचनायुतं सूच्यं ध्वनिमयं ध्वनिः नाम इदानीं घण्टा यदि रण्यते घण्टारणनेन अनुरणनमपि भवति वयं जानीमहे तत्र रिप्पल्स् अण्ड् वेव्स् आफ् सौण्ड् इति अनुरणनशक्तिमेव ध्वनिं कथयन्ति आलङ्कारिकाः सजेशन् सर्वत्र वर्तते पाश्चात्यम् एकं पद्यं पश्यन्तु तत्र विद्यते खलु क्रैस्तवानां मते क्रिस्तेन जलमपि मद्यायितम् इति तं दृष्ट्वा जलं मद्यति कथं मद्यति इति चेत् वाटर् साहर् लार्ड् अण्ड् ब्लश् इति कथयति कोऽपि कविः ब्लशिङ्ग् नाम लज्जा लज्जायां कपोले आरक्ते भवतः तस्मात् जलं तावत् जडं जडः कश्चन पदार्थः लडयोरभेदत्वेनापि जलम् इति भवति जलं स्वकीयं स्वामिनं क्रिस्तं वीक्ष्य लज्जितं तस्य शृङ्गारचेष्टा अनुभावरूपेण या लज्जा आरक्तता मुखे मुखे मुखं यदा आरक्तं भवति तदा लज्जा इति ज्ञायते सात्विकभावेषु भरतः लज्जामपि कथयति लज्जाम् अन्तर्भावं कुरुते तत्र वैन् तत्तु मद्यं रक्तवर्णे विद्यते रक्तवर्णेन विद्यते जलं तु मद्यं बभूव इति न कविः कण्ठोक्तं कथयति परन्तु कलर् चेञ्ज् वर्णव्यत्यासेनैव एवं जातम् अकथनेनैव सूचनं तु अन्यत् आङ्ग्लभाषायाः एव पद्यं स्वीकरोमि कलिल् जिब्रान् इति अत्यन्तम् उत्तमस्य कवेः वाट् इस् रूट् दट् इस् द फ्लवर् विच् डिनेड् फेम् इति कथयति मूलं नाम किं प्रख्यातिपराङ्मुखं पुष्पमेव मूलम् इति तन्नाम अत्र अपन्वतिः इत्यलङ्कारः विद्यते अपन्वती नाम सिद्धस्य असिद्धीकरणं सिद्धस्य निषेधपूर्वकम् अन्यस्य स्थापनं तत् अपन्वतिः इति
अंकंके शशंकिरे जलदिदे पंकं परे मेलिरे सारंगं कचिच्च सन् जगदिरे भुच्चाय भच्छन् परे इन्दोर्यद्दलितेन्द्र नील शकल श्यामं दरी दृश्यते तत्सान्द्रं निशिपीत मन्धतमसं कुक्षिस्तमाचक्ष्महे इति वर्तते उदाहरणं। तत्र कोलियानन्दे दीक्षितेन्द्राः अत्यन्तं सुन्दरम् उदाहरणं प्रयच्छन्ति। चन्द्रस्य कलङ्कं वीक्ष्य केऽपि कथयन्ति अत्र सारङ्गैव दृश्यते तस्मादेव मृगाङ्कः इति चन्द्रं कथयन्ति। अथवा शशः इव विद्यते छाया कलङ्कः तस्मादेव तं शशी इति कथयन्ति। इति भूच्छायं भूमेः छायां कथयन्ति केचन। परन्तु नास्माभिः सर्वम् अङ्गीक्रियते चन्द्रोदयादेव युगपत् चन्द्रोदयेन सह युगपदेव तमः निरस्तं तेन तमः निरस्तमिति हेतुन सम्पूर्णं तमः पीतं चन्द्रेण तस्य कुक्षौ विद्यमानं तमः एव विद्यमानम् अन्धकारमेव वयं कलङ्कत्वेन मन्यामहे इति तात्पर्यं। तन्नाम आल् पासिबिलिटीस् आर् प्रेसेण्टेड् अण्ड् दे आर् डिस्कार्डेड् अण्ड् सम् अदर् न्यू पासिबिलिटीस् प्रेसेण्टेड् अत्यन्तं रमणीयरूपेण एनं क्रमम् एव अपर्वतिः अलङ्कारः इति कथयन्ति। अत्र तावत् एवमेव वर्तते। वाटर् साहर् लार्ड् इट् गाट् क्वश् इति कथयन्ति खलु तत्र। अथवा एवमेव वाट् इस् द फ्लवर् रूट् दट् इस् द फ्लवर् विच् डिनेड् हिम् मूलं नाम प्रख्यातिपनाङ्मुखं पुष्पमित्ये यदा मूलं भूमौ निविष्टं तदा वृक्षः सुरक्षितः भवति। वृक्षस्य पोषणं स्थितिः सर्वं भवति। वृक्षस्य पुष्ट्यै मूलानि यतन्ते अहर्निशं यतन्ते जलमपि आनयन्ति आहारमपि आनयन्ति मूलेभ्येव वृक्षस्य प्राप्तिः। तदनन्तरम् अग्रे पुष्पाणि विकसन्ति। एवं पुष्पं नाम एक्सिबिशन् प्रदर्शनं। मूलं तावत् अत्यन्तम् आवश्यकम् अधिष्ठानभूतं तत्त्वं। तन्नाम केचन जनाः विद्यन्ते मूलसदृशाः प्रशस्तिप्रसिद्धिपराङ्मुखाः अन्तः एव तिष्ठन्ति न बहिरायान्ति। केचन जनाः पुष्पाणि वा दृश्यन्ते सर्वत्र बहिश्चक्षवः बहिर्भूताः परावृत्तयः परन्तु प्रत्यग्वृत्तयः मूलसदृशाः। एवं सर्वं ध्वनिरूपेण यद्विद्यते तत्तु अत्यन्तं मुख्यं तत्त्वं। तदर्थमेव आनन्दवर्धन काव्यस्यात्मा ध्वनिः इत्याह। एवं काव्यमीमांसायाः अपरः स्तम्भः वक्रोक्तिः तदनन्तरं ध्वनिः। वक्रोक्तिः नाम ब्यूटिफुल् एक्स्प्रेशन्। वि हेव् टु रेकग्नैज् ब्यूटि इन् दट् एक्स्प्रेशन्। तन्नाम सौन्दर्यस्य अभिज्ञानं ध्वनिना भवति। अभिज्ञानस्य अङ्गीकारोऽपि स्यात् अहं एनम् उत्तमः इति मन्ये। परन्तु उत्तमं यदि स्वीकरोमि यदि स्वीकुर्यां तदा अङ्गीकारबुद्धिरेव औचित्यम्। औचित्येन विना न सिद्ध्यति। प्रापर्टि इति कथयन्ति खलु औचित्यं कथमिव। इदानीं पश्यन्तु एकम् उदाहरणं पुनश्च दास्यामि। यतोहि अलङ्कारशास्त्रं काव्यमीमांसा उदाहरणेर्विना पदमेकं न गच्छति। तत्र कालिदासस्य कुमारसम्भवे द्वयं गतं सम्प्रतिशोचनीयताम् इति वटुवेषधारी शिवः आगत्य तपस्विनीं पार्वतीं प्रतारयति। वादोपवादैः तस्याः अन्तरङ्गं भावं जिज्ञासुः भावजिज्ञासुः आगत्य किञ्चित् वदति। तदा सः शिवः कपाली तं कपालिनं चन्द्रकला तथा त्वं द्वे च गच्छतः प्रार्थनापूर्वकं त्वञ्च चन्द्रकला च गच्छतः। तेन शिवसङ्गेन अत्यन्तं दुःस्थितिं यास्यतः। इवं मा स्यात् मा भूत् इति तात्पर्यं। पार्वती त्वं शिवं मा वृणीष्व इति। चन्द्रकला अत्यन्तम् अविवेकिनि शिवं वृणीय अत्यन्तं दुःस्थितिम् आप त्वं मा कुरु इति तात्पर्यं। तत्र पाठेषु पिनाकिनः इति वर्तते। पिनाकं नाम शिवस्य धनुः। तदपेक्षया कपालिनः इत्यनेन शिवे निन्दार्थकभावः विद्यते तिरस्कारः। भिक्षापात्रार्थं यस्य न किञ्चिदन्यद्विद्यते कपालमेव वृणुते इत्यनेन हन्त कीदृशी दुःस्थितिः शिवस्य अत्यन्तं निर्घृणः भावः तिरस्कारभावः इति। एवं
तत्र पिनाकी इति शब्दस्य अपेक्षया कपाली इति शब्दः एव युक्ततरः युक्ततमः इति तथा प्रतिपदं प्रतिवर्णं प्रतिवाक्यम् औचित्ययुतं स्यात् तथा भवेत् भर्तृहरेः एकं पद्यं विद्यते रात्रिर्द गमिष्यति भविष्यति सुप्रभातं भास्वानुदिश्यति हसिष्यति पङ्कजश्रीः इत्थं विचिन्तयति कोशगते द्विरेते साहंत हंत नलिनी गज उज्जहाद इति तत्रापि गमिष्यति भविष्यति इति सर्वे भविष्यार्थका शब्दाः गज उज्जहार इत्यत्र परोक्ष भूतकालस्य लिट्लकारयोगः कमले अन्तर्निहितः कमले बद्धः कश्चन अलिः भ्रमरः एवं चिन्तयति कमलं तु सूर्यास्ते मुकुलितं मुकुलिते कमले वर्तमानः अली एवं चिन्तयति रात्रिः गमिष्यति सुप्रभातं भविष्यति भास्वान् उदेष्यति सूर्यः उदेष्यति कमलं हसिष्यति अहं बहिर्गमिष्यामि सर्वत्र मधुपास्यामि एवं सर्वमपि चिन्तयन् आसं परन्तु अनुपदमेव ब्रह्ममुहूर्तात् पूर्वमेव रात्र्यवसानात् प्रागेव कश्चन मदोन्मत्तः मदावरः गजः समागत्य तां पद्मिनी तन्नाम कमलवल्लरीमेव चुण्डादण्डेन उज्झित्वा उज्झित्य मर्दयामास ममर्द नाशञ्चकार तन्नाम तत्र नाशञ्चकार गज उज्जहार इति लिट्लकारप्रयोगः Long ago, its destiny was decided. Man proposes, even women propose. But God disposes. Iti vartate khalu kaschana abhanatah eva meva asmavi kinchi chintyate paramto vidhina anyadeva vidhiyate vidhina darshitam prabhutvam iti. Evam auchityam tavat padye ekatra bhavishyatkalina shabdanam prayoga. भूयता प्रयोग अन्यत्र लिट्लकारस्य तत्र परमौचित्यं हेतुः एवम् औचित्यं स्यात् सर्वत्रापि औचित्यं स्यात् नो चेत् अस्माभिरङ्गीकर्तुं शक्यते इदानीं चलनचित्रेषु पश्यामः कृष्णदेवरायस्य कालीनं चित्रं किमपि रजतयवनिकायां अन् सिल्वर् स्क्रीन् पश्यामश्चेत् यदा कृष्णदेवरायः रथगामी आगच्छति तदा टार् रोड् मार्गेण आयाति चेत् कथम् औचित्यावः नैव तथा एवं स्यात् इदानीं पश्यन्तु सागरसङ्गमम् इति तेलुगुभाषायां जलङ्गेवलि इति तमिळ्भाषायामपि एकं चलनचित्रम् अत्यन्तं सुन्दरं नृत्यमधिकृत्य समागतं बहुकालात् पूर्वं तत्र ओं नमः शिवाय इति काचित् गीतिका विद्यते हिन्दोळरागेण निबद्धा सा गीतिका अत्यन्तं सुन्दरं सार्थकं साहित्यं तत्र अत्यन्तम् उत्तमं काव्यं परन्तु तत्र प्रकृति पार्वती नीतो नडचिन एडु अडुगुले स्वरसतकमै सगमदनिस इति समायाति अत्र हिन्दोळरागं ये जानन्ति औडवो रागः पञ्चैव स्वराः तत्र विद्यन्ते प्रकृति पार्वती शिवेन सह यदा सप्तपदीं सख्यम् आचचार तदा सप्तपद्यः एव सप्तस्वराः अभूवन् इति अत्यन्तं सुन्दरं काव्यं परन्तु सम्पूर्णरागः न आविष्कृतः कल्याणिना कल्याण्या रागेण अथवा शङ्कराभरणेन वा केनापि सम्पूर्णेन रागेण यदि स्वरसंयोजनं विहितं स्यात् तर्हि एवम् अनौचित्यं न भवति स्म ये सन्ति विद्वांसः ये ज्ञातशास्त्राः ज्ञातविद्याः ज्ञातकलाः ते एव जानन्ति पामराः न जानन्ति श्रवणाभिरामं गीतं परन्तु तत्र अनौचित्यं विद्यते तन्नाम शिवपार्वत्योर्दाम्पत्ये सप्तपदी न आचरिता केवलं पञ्चपदी इति अन्तः आदिदम्पत्योरेव विषये एवम् अनर्थः कारितः तथा औचित्यं तथा स्यात् रसः रसो नाम कः काव्यस्यात्मा सर्वथा ध्वनिः ध्वनेः परमं स्थानं तु रसः रसो नाम एञ्जाय्मेण्ट् आस्वादः रसो नाम तृप्तिहेतुः आनन्दकरः इति तत्र भगवान् भाष्यकारः शङ्करभगवत्पादः तैत्तिरीय उपनिषदे उपनिषद्व्याख्यायां भाष्ये कथयन्ति खलु तत्र भवन्तः आचार्यपादाः
नहि रसादृते कश्चित् अर्थः प्रवर्तते इत्याह तत्र भवान् भरतः मुनिः अर्थो नाम वेरि पर्पस् परमार्थः वेरि पर्पस् इति न केवलं मीनिङ्ग् इति अस्माभिरुच्यते देर् इस् नो मीनिङ्ग् इन् दट् वर्ड् नाम परमार्थ एव नास्ति तथा महतारूपेण अर्थशब्दः अत्र प्रयुक्तः नाट्यशास्त्रकारेण रसः तादृशः रस एव काव्यस्य आत्मा जीवभूतः तत्र किं रसो नाम तदुक्तमेव पूर्वं विभावानुभवव्यभिचारसंयोगात् इति उक्तं यदा भावाः सर्वेपि सुखदुःखसापेक्षत्वं गताः सुखदुःखसापेक्षभावरहिताः अपि सर्वे भावाः आनन्दरूपेण स्वद्यन्ते तदा ते रसत्वं गताः धनञ्जयः तत्र दशरूपक अन्ते दशरूपकं संहित दशरूपकसंहिते ग्रन्थे अन्ते एवं कथयति रम्यं जुगुप्सितमुदारमथापि नीचम् उग्रं प्रसादिगहनं विप्रपञ्च वस्तु यद्वाप्यवस्तु कविभावकभाव्यमानं तन्नास्ति यन्नरसभावमुपैति लोके रम्यं जुगुप्सितम् उदारं नीचं हृद्यं विकृतम् इति वा वस्तु अवस्तु वा ए थिङ्ग् आर् नथिङ्ग् परन्तु कविभावकभाव्यमानं तन्नास्ति यन्नरसभावमुपैति लोके कविना यदि भावितं तद्वस्तु अवस्त्वपि रसत्वमुपै नो चेत् ट्रेजिडि दुःखान्तं चलनचित्रं दुःखान्तं पुस्तकं काव्यं वा कथं वयं पठामः कथं वयं पश्यामः कथं वयम् आस्वदामः न भवति एवमेव अत्यन्तं करुणप्रधानाः रागाः भवन्ति शुभपन्तुवराळि वा शिवरञ्जनी वा अथवा भैरवी वा ईदृशाः भवन्ति रागाः एवमेव कथं वयं तत्सर्वम् इच्छामः तत्र स्वारस्यमस्ति इति हेतुना तन्नाम करुणोरसः आस्वादार्थः इति भवति एवं सुखदुःखभावस्तु लोकस्य स्थितिः आनन्दभावः लोकोत्तरस्य स्थितिः तस्मात् सर्वथा रसः आनन्दरूप एव यथा जीवन्मुक्तस्य जगदिदं भाति तथा रसिकस्य काव्यमपि भाति बहुकालात् पूर्वं मया एकं तमिळ्चलचित्रं दृष्टं तत्र MGR MG रामचन्द्रन् नायकः यदा सः केनापि हेतुना कारागारं प्रविशति तदा अग्रिमायां पङ्क्तौ विराजमानाः तद्भुक्ताः अत्यन्तम् अभिमानिनः ते वर्तन्ते ते तु चीत्कुर्वन्ति पोगादे अण्णा पोगाते इति तन्नाम चलनचित्रं ते निजजीवनमिव वास्तवं जीवनमिव पश्यन्ति इति एवं प्रमादः ते अरसिकाः अस्माभिः साक्षिभावेन द्रष्टव्यं जीवन्मुक्तः जगति सर्वत्र सौन्दर्यमेव पश्यति तदुक्तं खलु नारायणीयस्य कविः महान् भक्तश्च वैयाकरणवरेण्यश्चापि आसीत् भट्टतिरिः नारायणभट्टतिरिः सः चाक्यार् इति केरलदेशस्य रङ्गकर्मिणः तेभ्यः अनेकान् प्रबन्धं विरचय्य प्रदाय प्रयोगाः अपि दृष्टाः प्रयोगाः अपि कल्पिताः परन्तु नैकमपि प्रयोगं द्रष्टुं गच्छति स्म तदा चाक्यारनटाः सर्वे आगत्य अयि भो भट्टवर्य कृपया समायाहि अस्मान् प्रबन्धान् पश्य रङ्गस्थले तदा सः एवं प्रत्युत्तरमदात् यः कृत्वा विश्वरङ्गं रजनियमनिकं भानुदीपं विशालम् शश्वत्सन्तुष्टभानुदीपं विशालं कर्मौकोच्चण्डमर्गिकलयवशगान् वासनागानसक्तान् यस्मिन् कृत्वा विश्वरङ्गं रजनियमनिकं भानुदीपं विशालं कर्मौकोच्चण्डमर्दङ्गिकलयवशगान् वासनागानसक्तान् जीवच्छत्रान् मुकुन्दो घटयति सततं सस्वयं सूत्रधारः इति परमात्मा यः इदं जगदेव रङ्गस्थलं कृत्वा कृत्वा विश्वरङ्गं रजनियमनिकं रात्रेव यमनिका तन्नाम यमनिकायाः पृष्ठता यद्भवति न अस्माभिः द्रष्टुं शक्यते तदर्थमेव तां तिरस्करणीयमित्यपि कथयन्ति रजनियमनिकां भानुदीपं विशालं विश्वरङ्गस्य भानुरेव दीपः ज्योतिंषि सर्वाणि आकाशे विद्यमानानि तानि सर्वाणि लैटिङ्ग् हेतवे भवन्ति तस्मात् भानुदीपं विशालं
शश्वत् संतुष्ट संप्रेक्षकम् अखिल जगत् भ्रांतिनाट्यं वितत्य कर्मोगच्छन्द मार्दंगिकल वशगान् अस्माकं कर्माणि सन्ति खलु संचितागामि प्रार्थाख्यानि कर्माणि तानि सर्वाणि द्रुत विलंबित मध्य लयगतानि वादनानि भवन्ति अस्माकं रागद्वेषादयः भावाः एव रागाः भवन्ति जीवाः एव पात्रधारिणः भवन्ति एवं जगन्नाटकम् अहर्निशं पश्यन्नस्म्यहम् तस्मात् प्ले वितिन् प्ले इव विश्वनाटके अन्यदिव नाटकं न किञ्चिदपि अपेक्षितम् इति जीवन्मुक्ताः यथा जगदिदं पश्यन्ति तथा स्वरसः सहृदयः तन्नाम ऐडियल् कमर्शियल् सोऽपि पश्यति काव्यम् इति एवं रसो नाम सुखदुःखातीतः कश्चन भावः सुखदुःखादीनि इन्द्रियस्पर्शेनैव वेद्यानि भवन्ति परन्तु आनन्दः अन्तरिन्द्रियवेद्यः आत्मैकवेद्यः भवति तथा रसो नाम तादृशः एवं चत्वारः अंशाः भवन्ति एतं अंशचतुष्टयमेव निरूपयितुं भरतादारभ्य अद्यावधि नैके अलङ्कारिकास्सन्ति नैकेषाम् अलङ्कारिकाणां महान्तः ग्रन्थाः वर्तन्ते भरतः भामहः दण्डी तत्पूर्वम् अविद्यमानाः ग्रन्थाः येषां लेखकानां मेधाविरुद्रः मङ्गलः इत्यादयः तदनन्तरं वामनः रुद्रटः उद्भटः आनन्दवर्धनः अभिनववादः रुय्यकः कुन्तकः मम्मटः विश्वनाथः विद्यानाथः सर्वत्र भारतदेशे सर्वत्र सर्वेष्वपि प्रान्तेषु दण्डी दक्षिणभारतीयः काञ्चीपुरीवासी अजितसेनः कर्णाटकदेशवासी वेमभूपालः विश्वेश्वरदीक्षितः चमत्कारचन्द्रिकस्य चन्द्रिकायाः कर्ता आन्ध्रदेशीयाः एवं दक्षिणभारतादपि आगताः महाराष्ट्रदेशीयः हेमाद्रिः सोऽपि आलङ्कारिक आसीत् भक्तिरसप्रतिपादकः आसीत् वो ओरिस्सा वोड्रदेशवासी तावत् अयञ्जनः विद्याधरः एकावली इति ग्रन्थस्य निर्माता मलिनाथः अत्यन्तं प्रमुखः प्रसिद्धः व्याख्याता तथा च आलङ्कारिकोऽपि आसीत् तरला इति व्याख्यानं व्यधात् तस्य एकावल्याः तदनन्तरं विद्यानाथः आन्ध्रदेशीये एव तस्य प्रसिद्धः आलङ्कारिकग्रन्थः प्रतापरुद्रीयम् एवं पश्यामश्चेत् मध्यभारते राजशेखरः आसीत् गुजरात् प्रदेशे गुणचन्द्ररामचन्द्रो तयोः गुरुः हेमचन्द्रः वाग्भटः एवं काश्मीरेषु नैके जनाः आसन् बङ्गाले कविकर्णपूरः आसीत् रूपगोस्वामी इत्यपि आसीत् एवं समग्रे भारते देशे सर्वेषु प्रान्तेष्वपि आलङ्कारिकाः आसन् इदानीमपि वर्तन्ते इदा अद्यावधि विकल्प्यन्ते नैके अलङ्काराः विकल्पन्ते एवं वर्तते सर्वाणि शास्त्राणि अत्र दत्तयोगदानानि अलङ्कारशास्त्रस्य जीवतत्त्वभूतं रसतत्त्वं तु वेदान्तदृशा व्याख्यातम् तत्र रसिङ्गाधरकारः वर्तते जगन्नाथः तदनन्तरम् अद्वैताचार्याः मधुधरसरस्वतीपादाः तेषां भगवद्भक्तिरसायनं तदनन्तरं विश्वनाथः साहित्यदर्पणकारः वोड्रदेशीयः एतेषां सर्वेषां रसतत्त्वनिरूपणं वेदान्तशास्त्रानुरोधेन प्रतिविज्ञाशैवदर्शनानुरोधेन तदपि वेदान्तशास्त्रस्य सन्निभमेव तत्र महामहेश्वरेण अभिनवगुप्तेन एवं रसतत्त्वस्य निरूपणार्थं वेदान्तशास्त्रं पूर्वं तावत् भट्टनायकेन साङ्ख्यदृशा तथा च मीमांसादृशा एवमपि भिन्नैः दर्शनैः दृष्टाः अलङ्कारतत्त्वाः अलङ्कारांशाः अलङ्कारस्य अधिकरणभूताः नैके विषयाः अनुमानमेव काव्यतत्त्वमिति मन्वानः आसीत् महान् तार्किकः महिमभट्टः एवं तथा शङ्कुकः इति रसतत्त्वमपि न्यायशास्त्रदृशा एव व्याचक्ये तत्रापि न्यायशास्त्रस्य प्रस्तावो विद्यते तात्पर्यमेव वृत्तिः तात्पर्यमेव प्रधानं तत्त्वमिति भोजः धनञ्जयः तत्सोदरः धनिकः एवं पूर्वमीमांसायाः तत्पत्काराः अपि वर्तन्ते ध्वनिसिद्धान्तस्य प्रेरणा तु व्याकरणशास्त्रादेव उत्पन्नः तत्र
प्रथमेः विद्वांसो वैयाकरणः इति कथयति आनन्दवर्धनः स्फोटसिद्धान्तानुगुणमेव ध्वनिसिद्धान्तमपि तेन न्यरूपितं तत्र व्याकरणदर्शनं व्याकरणशास्त्रम् एवं सर्वाणि च शास्त्राणि अलङ्कारशास्त्रस्य पुष्टये स्वीयं स्वकीयं योगदानं ते दत्त्वा शास्त्रमिदं कृतार्थयामासु एवं विद्यते स्थिति तत्र सर्वे वर्णाः अपि अत्र समायोजिताः तन्नाम अलङ्कारशास्त्रनिर्माणे ब्राह्मणाः सन्ति क्षत्रियाः सन्ति वैश्याः सन्ति शूद्राश्च सन्ति यद्युच्यते सार्ववर्णिको वेदः इति नाट्यशास्त्रं कथयति नाट्याचार्यः नाट्यशास्त्रकर्ता महर्षिः भरतः एवं शास्त्रमिदमपि सार्ववर्णिकं शास्त्रं तदर्थं विश्वानुभवरूपेण विद्यमानं तदर्थमेव सर्वमपि काव्यजातं पाश्चात्यं वा पौरस्त्यं वा आधुनिकं वा प्राचीनं वा सर्वमपि मीमांसितुं शक्यते अनेन शास्त्रेण न केवलं साहित्यं सङ्गीतं नृत्यं चित्रं शिल्पं मयैव सर्वमिदं निरूपितं मदीयेषु ग्रन्थेषु लेखनेषु बहुधा प्रपञ्चितम् एवं महदिदं विद्यते शास्त्रं महतीयस्य व्याप्तिः महत् स्वारस्यम् अत्यन्तं महत् प्रयोजनञ्च विद्यते महत्तमं प्रयोजनं विद्यते तस्मात् सर्वैः तदुच्यते खलु भगवती तत्र भवति श्रुतिराः यदेव ज्ञानेन कुरुते तदेव वीर्यवत्तरं भवति तस्मात् ज्ञानपूर्वकं क्रियते चेत् अस्माकम् आस्वादः इतोपि उत्कृष्टः परिष्कृतः भवति येन इतोपि अस्मदानन्दानुभवः उन्नतः भवति तज्ज्ञायते एव तैत्तिरीयोपनिषद येषाम् आनन्दानुभवः उत्तमः उन्नतः त एव दैवांशयुताः भवन्ति मनुष्यानन्दादारभ्य ब्रह्मानन्दपर्यन्तं सोपानरूपेण निःश्रेणीयरूपेण तैत्तिरीये विद्यते खलु तस्य आनन्दानुभवस्य आधिक्यं यस्य स एव उत्तमः न तु येषु अत्यन्तं विपुलानि वस्तूनि सन्ति अत्यन्तं धनं वर्तते न येषाम् आनन्दाधिक्यं त एव उत्तमाः त एव अत्यन्तं पूजनीयाः मान्याः भवन्ति यस्य आनन्दः स न बिभेति न भाययति च एवं विद्यते निर्वैरं विश्वप्रेम सर्वमपि एवं भवति तदर्थमेव तत्र भवद्भिः महर्षितुल्यैः विद्यारण्यस्वामिभिरपि स्वकीयेषु ग्रन्थेषु तथा तत्पूर्वाश्रमार्जैः सायणाचार्यैः तत्र भवद्भिरपि एवं शास्त्रस्य माहात्म्यं प्रपञ्चितं तत्सर्वम् अलङ्कारशास्त्रसुधारितौ तथा च पञ्चदश्यां तत्र द्रष्टुं शक्यते अलपति विस्तरेण प्रायेण अतीतः समयः दश वा पञ्चदशनिमेषपर्यन्तं वा अहमस्मि सिद्धा ये जिज्ञासवः ये सन्ति प्रश्नान् पृच्छन्तु यथाशक्ति यथामति अहम् उत्तरं दातुं यते नमस्काराः सर्वैः चित्रार्पितारम्भमिव अवस्थितुं कृपया मुखरा भवन्तु न तु मौखर्यं लाघवकरम् भवतां वचनानि श्रुत्वा कः दुस्साहसं कुर्यात् पुनः तत्र वचने इत्येव भाति महाभागाः किन्तु यस्य ये केऽपि श्रोतारः प्रष्टुमिच्छन्ति चेत् कृपया हस्तम् उन्नयन्तु देर् इस् अ हेण्ड् रेस् सिम्बल् विच् यु केन् यूस् टु आस्क् एनी क्वश्चन्स् कृपया पृच्छन्तु शब्दप्रमाणम् अस्माकं लिप्यपेक्षया शब्द एव प्रमाणं श्रुतिप्रमाणम् I'm sure you can ask in English too if you are tena karanena etan mast iti na nagaratna namaste mahodaya mama nama nagaratna nagarataha bhavatah bhashanam sam sanskrita sagare mautikam
प्रार्थितवती इति मन्ये महोदय तादृशम् अस्ति भवतः भाषणं काव्यमीमांसा किञ्चित् अवगतम् इति मन्ये महोदय भवतः भाषणं सार्थको जातः मदीयः उपक्रमः प्रयत्नो वा सर्वं प्रश्नं प्रष्टुम् अर्हता अस्ति वा नास्ति वा इति अहं न जानामि किन्तु भाषणं बहु सम्यक् आसीत् काव्यमीमांसा इत्युक्ते किम् इति एक ज्ञानम् अवगम्यते महोदय धन्यवादः महोदय बहु धन्यवादाः एतत् सन्दर्भम् अस्माकं कृते भवान् ददाति इति महान् सन्तोषः महोदय अत्र आयोजका एव अभिनन्दनीयाः आदौ योजकस्तत्र दुर्लभ इत्याह खलु सुभाषितं तत्र ये इतोपि जिज्ञासवः अधिकाधिकं ज्ञातुम् इच्छन्ति ते प्रायेण देशभाषासु विद्यमानानि कानिचन पुस्तकानि पठेयुः यथा कर्णाटवाचि भारतीयकाव्यमीमांसे इति तीनं श्रीकण्ठय्य इति विदुषा अत्यन्तं सुन्दरस्पृहणीयविधानेन लिखितं पुस्तकम् अत्यन्तम् उपादेयं तत् पठन्तु ये कन्नडभाषा ज्ञातारः ते अवश्यं पठन्तु इति येषां कन्नडभाषायां गतिः सम्यक्तया नास्ति ते तु तेलुगुभाषीयास्य सन्ति चेत् पुल्लिल श्रीरामचन्द्रुडुवर्यस्य अलङ्कारशास्त्रचरित्र इत्येव पुस्तकं पठितुमर्हन्ति हिन्द्यां नैकानि पुस्तकानि सन्ति तेन श्रीकण्ठय्यवर्यस्य भारतीयकाव्यमीमांसे पुस्तकम् इण्डियन् पोलिटिक्स् इत्यनेन अनया शीर्षिकया एन् बालसुब्रह्मण्यम् इति वर्येण साहित्य अकादेमी द्वारा अनूद्य प्रकाशितं वर्तते तत् पठितुमपि शक्यते अथवा हिरियण्णवर्यः तेन श्रीकण्ठय्यवर्यस्य आचार्यः आसीत् अत्यन्तं प्रमुखः वेदान्तज्ञः दर्शनशास्त्रज्ञः काव्यमीमांसाकोविदः Here was a man who never wrote a useless word iti vartate kirti tadrusha sa vidwan art experience iti pustakam nirmame tatra api bahuni uttamani santi tatvani bahu uttamaha vishayaha vartante sarabhutena vartate sarabhutatvena vidyate santi mayaiva rachitam alankar shastra iti atyantam laghukayaha koshah rachitah कन्नडभाषया तत्रापि द्रष्टुं शक्यते इतोपि अत्र शास्त्रजिज्ञासा येषां वर्तते महती तेषाम् अग्रे गन्तुं भूसामग्री विद्यते बह्वी वर्तते सामग्री यतोहि अहं मन्ये इदानीमपि अक्षुण्णरीत्या अस्खलितरीत्या भारतीयप्रज्ञामाश्रित्य चिन्तनं कर्तुम् अध्येतुम् अन्वयञ्च विधातुं शक्यते चेत् कतिपयशास्त्राणि विद्यन्ते अङ्गुलिमेयानि एव शास्त्राणि वर्तन्ते तथा एस् दे आर् इति अन्वेतुं तत्र अन्यतमं तावत् अलङ्कारशास्त्रम् अथवा साहित्यशास्त्रम् इति अपराविधं तस्य पूर्वतनं नाम क्रियाकल्प इत्यासीत् वात्स्यायनस्य कामसूत्रेषु एव चतुष्षष्टिकलानां कलासु अन्तर्गतम् इदं तत्त्वं काव्यकल्पः क्रियाकल्पः इति प्राचीनं नाम येषाम् इतोपि अग्रे गन्तुं वर्तते आसक्तिः ते डाक्टर् वि राघवन् इति महान् विद्वान् आसीत् तमिळ्नाडुप्रदेशे तेन बहूनि पुस्तकानि रचितानि अत्यन्तं प्रौढानि पुस्तकानि कथं कान्सेप्ट्स् इन् अलङ्कारशास्त्र भोजाशृङ्गारप्रकाश दि कान्सेप्ट् आफ़् ब्यूटिफुल् इन् सान्स्क्रिट् इत्यादीनि तत्र द्रष्टुं शक्यते तथैव कन्नडभाषया डी वि गुण्डप्पवर्यस्य जीवनसौन्दर्य मत्तु साहित्यशक्ति इत्यादिषु पुस्तकेषु तथा तिप्पेरुद्रस्वामी इत्यनेन तौलनिकाव्यमीमांसा इति पाश्चात्यपौरस्थ्य जगतः जगतोः काव्यमीमांसातत्वानि कीदृशानि सन्ति इति तदपि लिखितम् एवं पाश्चात्यैः अपि बहुधा लिखितं परन्तु अस्माभिः सावधानैः भाव्यं यतोहि रसा रीडर् इति एकं पुस्तकं शेल्डन् पोल्लाक् इत्यनेन विदुषा लिखितं तत्र अत्यन्तम् असद्रूपाणि असम्बद्धानि च वर्तन्ते विषयाश्च नैके दुरभिसन्धिना लिखिताः वर्तन्ते तदर्थम् अस्माभिः अप्रमत्तैर्भाव्यं यतोहि येषां
तत्र हृदयमेव नास्ति, ते कथं तस्य अन्तर्भावं द्रष्टुं वा निरूपयितुं पारयन्ति? न तथा भवति. तस्मात् पाश्चात्यविदुषां यस्य कस्यापि केषां केषामपि पुस्तकानि अस्माभिः अत्यन्तम् अवधानेन जागरूकतया परिशीलनीयानि सन्ति. तत्रापि उत्तमाः सन्ति. एस्थेटिक् रप्चर् इति मेसन् अण्ड् पटवर्धन् इत्यनयोः वर्तते पुस्तकम्. एवं वर्तते, बहूनि पुस्तकानि सन्ति. परन्तु अस्मद् अनुभवानुरोधेन भवेत् शास्त्रं, यतोहि शास्त्रं तु अनुभवस्य शोधनार्थं भवति. अनुभवेन न यदि न प्रमाणीकृतं शास्त्रं तर्हि प्रश्नार्थमेव भवति. अनुभवो नाम न केवलं सापेक्षः अनुभवः, निरपेक्षः अनुभवः, वैश्विकः अनुभवः. तस्मात् येषां वेदान्ततत्त्वम् अद्वैतवेदान्तहृदयं न ज्ञायते, ते सम्यक्तया कलास्वादं कर्तुं, काव्यमीमांसा सूक्ष्मान् ज्ञातुं, किं बहुना किम् अधिकेन जीवितुमपि न सम्यक्तया पारयन्ति. एतत् तत्त्वं सत्यं. तदर्थम् इह परजीवनार्थं वेदान्ततत्त्वम् अत्यन्तम् आवश्यकं. तदनुरोधेन एव भवति. अहं सर्वथा वच्मि, यथा ब्रह्मास्वादसहोदरः इति रसानन्दं वदन्ति, तथैव ब्रह्मास्वादस्य अनुजः रसः इति रसास्वादः, तथैव वेदान्तशास्त्रस्य अनुजः साहित्यशास्त्रम्. तस्मात् अनयोः शास्त्रयोः अत्यन्तं पारस्परिकं वर्तते. सर्वमिदमपि कृति निधाय जिज्ञासुभिः अग्रे गन्तव्यम्. अपि वर्तते प्रश्नः कोऽपि? अस्माकं कलाः याः सन्ति, नर्तनं वा गीतं वा यत्किञ्चिदपि, तत्र एते अंशाः एव भवन्ति. तदर्थं केवलं तदुच्यते खलु, अन्धीभूय गुणागुणेषु तरवो वातावधूता इव श्लाघन्ते इति साहितीं प्रसवतीम् अज्ञास्ततः किं फलं, जानन् व्यङ्ग्यचमत्कृतिरसगतिरर्थौचितीरादरादन्तशर्म यदश्रुते सहृदयः सा जीवनाडी कवेः इति. यथा वातोद्धूताः वृक्षाः एवम् एवम् आन्दोलनं कुर्वन्ति, आन्दोलिताः भवन्ति, तथा केवलं सङ्गीतम् अहो अहो मधुरम् अहो मधुरम् इत्यनेन किं प्रयोजनं? जानन् व्यङ्ग्यचमत्पतिः स्वारस्यं किं, तत्र वैशिष्ट्यं किं, तत्सर्वम् अस्माभिः ज्ञातव्यं, तदा एव शक्यते आस्वादः. यदि आस्वादः दृढतरः भवति तर्हि अस्माकम् आनन्दानुभवः अपि विशालः भवति. यदा आनन्दानुभवः विशालो भवति तदा तृप्तिर्जायते, येन लोकाश्रयत्वं शनैश्शनैः अल्पीयान् भवति, तेन आत्माश्रयत्वं सिद्ध्यति, आत्माश्रयत्वेन ब्रह्मसायुज्यस्य मार्गोऽपि भवति. तस्मात् अनायतप्राणम् असंयताक्षम् अब्रह्मचर्यानशनादिखेदः चित्तं महेशं निभृतं विधातुं सिद्धः कवीनां कवितैव योगः इत्यः नीलकण्ठदीक्षितः. कवितैव योगः कलायोगः इति विद्यते. अहं पौनःपुन्येन अविरतं वच्मि, श्रमेण विना वच्मि, यतोहि कला च योगः, अस्माकं सर्वे च इति अंशाः योगभूताः. तदुक्तं खलु याज्ञवल्क्यस्मृतौ, वीणावादनतत्त्वज्ञः श्रुतिजाति विशारदः कालज्ञश्च अप्रयासेन मोक्षमार्गे अधिगच्छति. सङ्गीतं यथा योगाय, तदुच्यते खलु मोक्षमुगलदा इति त्यागराजस्वामिभिः, सङ्गीतज्ञानहीनेभ्यः किं मोक्षः करभदरसमानः भवति? नैव. तथैव येषां काव्ययोगः नास्ति, कलायोगः नास्ति, भक्तियोग कर्मयोग ज्ञानयोग इव कलायोगोऽपि योगः. तथा स्मत् पूर्वजैः पूर्वसूरिभिः शास्त्रमिदं निष्पन्नं तथा निरूपितं वर्धितं. तदुक्तं खलु अलब्धमीहे धर्मेण
लब्धं यत्तेन पालयेत् पालितं वर्धयेन् नित्यं वृद्धं पात्रेषु दापयेत् इति तथा वयं जनाः योग्याः इति मत्वा महर्षिभिः महर्षितुल्यैः शास्त्रकारैः विद्येयं प्रापिता हस्तसात्कृता अस्माभिः परन्तु विद्या सम्यक्तया रक्षणीया प्रसरणीया वर्धनीया च विद्यायाः फलमपि प्राप्तव्यम् एवं विद्यते यतोहि मम तु बहु खेदः अयं खेदं जनयति अयं विषयः नैके विद्वांसः नैके वाक्यार्थगोष्ठीप्रवर्तकाः विशिष्य मठेषु अलङ्कारशास्त्रस्य प्रवेशं नाङ्गीकुर्वन्ति अन्तः कियान् दुर्विपाकः इत्यहं मन्ये यतोहि वेदान्तशास्त्रस्य अत्यन्तं निकटं शास्त्रं न तर्कशास्त्रं न मीमांसाशास्त्रं नापि व्याकरणं शास्त्रम् अनुभवप्रधानमिदं शास्त्रं तदुच्यते वेदान्तवादिनां तु अत्र अनुभवः प्रमाणम् इति शङ्करभगवत्पादानां ब्रह्मसूत्रे आदावेव एवं न केवलं धर्मजिज्ञासायमेव श्रुत्यादेव प्रमाणम् इति कथयता तत्र भवता आचार्येण अनुभवः वर्तते प्रमाणत्वेन इति अनुभवप्रामाण्यं न तार्किकाः न शाब्दिकाः नापि मीमांसकाः नापि तान्त्रिकाः अङ्गीकुर्वन्ति अनुभवस्य प्रामाण्यं तु आलङ्कारिकाः अङ्गीकुर्वन्ति तदर्थं सहृदय संवेद्यमेव सर्वमिति तदर्थम् अस्य शास्त्रस्य प्रवर्धनं कार्यम् इति भवतां समक्षम् अहं निवेद्य विरमामि नमस्कारः लोकोत्तराणि नितान्तम् आस्वादनीयानि आचार्याणां गणेशमहाभागानां वचांसि तेषां भाषणानन्तरं मम वचनानि तु वार्तामात्रत्वेनापि युज्यन्ते वा इति महती संशीतिः मयि विद्यते एव आदावेव शुष्कवैयाकरणाः इति भत्स्यामहे वयं तत्रापि अत्र एतादृशैः पदे पदे रसभूयिष्ठैः वचनैः सह कान्ट्रास्ट् भवति तत्र विभूषणं मौनम् अपण्डितानाम् इति मौनमेव वस्तुतः न्यायतः आश्रयणीयं भवति अस्मादृशां तथापि कृतघ्ने नास्ति निष्कृतिः इति स्मृतिः माम् अस्मिन् दुष्करे धन्यवादनिवेदनकर्मणि नियोजयति यस्मिन् जहात्यतिशयोक्तिरलङ्कृतित्वम् इत्यादि आचार्यैः उल्लिखितः श्लोकः प्रायः अत्रापि अन्वेति केनापि प्रकारेण अस्य उपन्यासस्य रमणीयत्वं वर्णयितुं मयि सामर्थ्यं न विद्यते गणेशवर्याणां वैदुष्यं निरर्गलं प्रवहन्ती वाक्सरस्वती यथा संस्कृतकाव्ये काव्यशास्त्रे तथैव आङ्ग्लकाव्येषु आङ्ग्लसाहित्यशास्त्रे तथैव सङ्गीते तथैव वेदान्ते एवं सर्वत्रापि अप्रतिमं प्रभुत्वं साश्चर्यं स्मारं स्मारं न पश्यन्ती ब्राह्मणाय प्रियमन्यं ननामसा इत्युक्तरीत्या नमो वाकमात्रं व्याहर्तुं प्रभवामि अद्य गणेशवर्यैः उद्धृताः केचन श्लोकाः श्रुतपूर्वाः किन्तु अद्य यादृशं स्वारस्यं सौन्दर्यं तेषु गणेशवर्याणां व्याख्यासाहाय्येन अनुभूतं तत्तु न पूर्वं कदापि आसीत् एवमेव ये नूतनाः श्लोकाः अद्यैव प्रथमतया श्रुताः तत्रापि ईषदपि क्लेशं विना रसास्वादः साधितः अपि च अत्यन्तं विशिष्टः अंशः अन्तेपि यथा तैः पुनः पुनः उक्तं वेदान्तशास्त्रेण सह साहित्यशास्त्रस्य कथं समन्वयः समवायसम्बन्धः इव वर्तते तत्तु बहु सम्यक् प्रतिपादितम् आचार्यैः एतादृशेन अत्युत्कृष्टेन उपन्यासेन अस्मान् अनुगृहीतवन्तः आचार्याः शतावधानिनः गणेशमहाभागाः तेभ्यः भूयो भूयः प्रणतिपूर्वकं नमस्सुमाञ्जलिं व्याहरामि व्योमसंस्थायाः संस्कृत संस्कृति संस्कारसेवा कर्मणि तत्र भवतां भगवत्याः वाग्देव्याः परिपूर्णानुग्रहपात्राणां विदुषां
आशिषः वयं सर्वदा कामयामहे। अद्य समुपस्थितेभ्यः सर्वेभ्यः धन्यवादान् व्याहृत्य विरमामि। श्वः भानुवासरे अस्मिन्नेव समये सार्ध षड्वादने डॉक्टर रंगन महाभागानां उपन्यासः भविष्यति रामराज्यकल्पना इति विषयम् अधिकृत्य। तत्रापि सर्वे समुपस्थिताः भवन्तु इति प्रार्थये। सर्वेभ्यः प्रणामाः।